श्रीरामभक्ततद्भक्तनिष्ठोऽयं कृष्णसंज्ञकः श्रीभरामपुरे जातो भूयन्मे कामधुग्गुरुः श्रीरामचरणद्वन्द्ववार्धिचन्द्रोदयोपमः श्रीकृष्णपूजानिरतः कृष्णो मां सदावतु श्रीसमीरपदाम्भोजषट्टदो अमरशक्तिमान् अतीतानागतज्ञानी स कृष्णो मां सदावतु श्रीसमीरमताम्भोधिमग्नानां पुण्यकर्मणां भूसुराणां पादकञ्जे रतः कृष्णो मां सदावतु यत्स्पष्टधूपधूमस्य सेवनाद्रोगजातयः तत्क्षणादेव नश्यन्ति स कृष्णो मां सदावतु यस्य देवो भारतीशस्तद्वदिष्टप्रदायकः अदृष्टासक्तदोषाश्च स कृष्णो मां सदावतु यस्य देहोऽतिसौरभ्यपूरितोऽतिसुलक्ष्मवान् फणिराडिव यो वक्ता स कृष्णो मां सदावतु समीरभक्तसक्कोऽसौ भक्तानां भुक्तिमुक्तिदः दयाभर्तचित्तज्ञः स कृष्णो मां सदावतु यदिदं कृष्णसंज्ञस्य गुरो प्रीतिकराष्टकम् शृणुयाद्श्रावयेद्भक्ष्या पठेद्वा सुसमाहितः तस्य बुद्धिर्विहङ्गेशपतौ वातसुते तथा राघवेन्द्रपदद्वन्द्वे निश्चला भवति ध्रुवम् पुण्यं पापहरं गुह्यं पवित्रं सर्वसाधकम् आयुष्यं च यशस्यं च सर्वोपद्रवनाशनम् तस्मात् सर्वप्रयत्नन ये पठन्ति द्विजोत्तमाः सर्वान् कामानवाप्यान्ते प्रयान्ति हरिमन्दिरम् महिषि कृष्णसूरेस्तु सूनुनात्यल्पबुद्धिना कृष्णायुधकराद्वेन रचितं श्रीगुरोर्मुदे इति महिषिचक्रपाणिना विरचितं श्रीभरामपुरीनिलय श्रीमत्कृष्णार्यस्तोत्रं सम्पूर्णम् श्रीकृष्णार्पणमस्तु।